तस्मिन् योगे यः हेतुः देवदत्तः बिभेति, केन कारणेन बिभेति? चोरकारणेन बिभेति। तर्हि हेतुः चोरः वर्तते, तस्मात् तस्मिन् हेतौ अपादानसंज्ञा भवति। अतः देवदत्तः चोरात् बिभेति इति हेतुः यः चोरः वर्तते तस्मात् अपादानसंज्ञा तथा च चोरात् बिभेति इति। चोरात् त्रायते इत्यपि, चोरात् त्रायते इत्यपि। देवदत्तः यज्ञदत्तं चोरात् त्रायते, देवदत्तः यज्ञदत्तं चोरात् त्रायते, बीत्रा इति उक्तं। त्रार्थेपि योगे तस्य यत् कारणं वर्तते तस्मात् कारणात् अपादान संज्ञा भवति, अपादाने च पंचमी भवति। तस्मात् त्राणं कस्मात् क्रियते? चोरात् क्रियते, तस्मात् चोरः अपादानसंज्ञकः भवति। चोरात् पंचमी विभक्तिः भवति चोरात् इति। भयहेतुः किम्? अरण्ये बिभेति त्रायते वा? अरण्ये बिभेति त्रायते वा? भयस्य हेतुः अरण्यं नास्ति। अरण्ये विद्यमानाः पशवः अथवा अरण्ये दृश्यमानः अंधकारः अन्यदेव भयस्य हेतुः, अरण्यं भयस्य हेतुः नास्ति। तस्मात् भयहेतुः एव अपादानसंज्ञकः भवति, अरण्यं भयहेतुः नास्ति इति कारणतः अरण्ये बिभेति, अरण्ये त्रायते इत्येव। अरण्यात् त्रायते, अरण्यात् बिभेति इति नास्ति। यदि वस्तुतः भयस्य हेतुः अरण्यमेव तदानीं तु पंचमी भवत्येव। यदि वस्तुतः भयहेतुः अरण्यमेव, कश्चित् अरण्यं दृष्ट्वैव बिभेति, कश्चित् अरण्यदर्शनेनैव भीतः जायते, तदानीम् अरण्यात् बिभेति इति भवितुमर्हति। परन्तु यदि सामान्यतया अरण्ये बिभेति त्रायते इत्यस्य तात्पर्यमिदं भवति, अरण्यात् न बिभेति, अरण्ये विद्यमानेभ्यः पशुभ्यः वा अरण्ये विद्यमानात् अंधकारात् वा बिभेति। तस्मात् अरण्ये इति भयहेतोः अधिकरणमेव अरण्यं, तस्मात् अरण्यम् अपादानसंज्ञं नास्ति। एवञ्च भीत्रार्थानां भयहेतुः इति सूत्रेण विधीयमाना अपादानसंज्ञा भयहेतुश्चेतेव भवति, नो चेत् न भवति। चोरात् बिभेति इत्यत्र भयहेतुः साक्षात् चोरः, अरण्ये बिभेति इत्यत्र भयहेतुः साक्षात् अरण्यं नास्ति, अरण्ये विद्यमानाः पशवः। यदि साक्षात् अरण्यादेव कश्चित् बिभेति तर्हि अरण्यात् बिभेति इति भवितुमर्हति। एवञ्च भीत्रार्थानां भयहेतुः इति सूत्रस्य एषः अर्थः भवति। सम्प्रति अपादानकारकविषये विचारः प्रवर्तते। तत्र किन्नाम अपादानं, भीत्रार्थानां भयहेतुः इत्यादि विषयाः चर्चिताः। इदानीं तदेव किञ्चित् अनुवर्तयामः। क्व क्व अपादानसंज्ञा भवति, पंचमी विभक्तिश्च भवति इति विचारः प्रवर्त्यते। पराजेरसोढः इति एकं सूत्रम्। पराजेः प्रयोगे असह्यः अर्थः अपादानसंज्ञकं स्यात् इति सूत्रार्थः। अध्ययनात् पराजयते इति उदाहरणम्। पराजयते अध्ययनात् इत्युक्ते ग्लायति इत्यर्थः, अध्ययनात् पराजयते इति। पराजेः पराजयते पराजि धातुः स प्रयुक्तः। पराजेः योगे असह्यः अर्थः अपादानं स्यात्। अध्ययनम् अत्र असह्यं, मानवकस्य असह्यम् अध्ययनं, तस्मात् अध्ययनात् पराजयं प्राप्नोति इति। अतः यः अर्थः असह्यः पराजेः, सः अर्थः अपादानसंज्ञकः स्यात्।
पराजयेः प्रयोगे यः अर्थः अध्ययनार्थः असह्यः माणवकस्य कृते तस्मात् सः पराजयं प्राप्नोति। अतः अध्ययनात् पराजयते इति उदाहरणम्। एवञ्च परन्तु शत्रून् पराजयते इति तु भवत्येव, विपराभ्यां जेः इति आत्मनेपदम्। अन्यथा जयति इति विपराभ्यां जेः इति परायोगे जयधातोः आत्मने पदं भवति, तेन पराजयते इति रूपं सिद्धं। शत्रून् पराजयते इत्येव। यतः अत्र तु असह्यव्यवहारः नास्ति, अभिभवति इत्यर्थः तावदेव। तस्मात् शत्रून् पराजयते इत्येव रूपम्। एवञ्च यस्मात् पराजयः तस्मात् अपादानसंज्ञा तस्माच्च पंचमी विभक्तिः इति। श्लोकात् पराजयते इति श्लोकं वक्तुं पराजयं प्राप्नोति इत्यर्थः। एवञ्च असह्यः यः अर्थः सः अर्थः अपादानसंज्ञकः स्यात् इति फलितः सूत्रार्थः अध्ययनात् पराजयते इति उदाहरणम्। वारणार्थानाम् ईप्सितः इत्यपरं सूत्रम्। वारणं तदर्थश्च। वारणं नाम प्रवृत्तिविघातः, प्रवृत्तेः निरोधः वारणं। तदर्थकानाञ्च वारणार्थानां धातूनां प्रयोगे ईप्सितः यः अर्थः सः अपादानं भवति इति सूत्रार्थः। वारणं स्यात् वारणार्थकं स्यात् तादृशधातूनां प्रयोगे ईप्सितः अर्थः अपादानसंज्ञं प्राप्नोति। यथा उदाहरणं यवेभ्यः गां वारयति इति। अत्र ईप्सिताः यवाः, तस्मात् पंचमी भवति, अपादानसंज्ञा भवति, पंचमी भवति। यवेभ्यः गां वारयति। गां वारयति, गां वारयति, अत्र वारणम् अर्थः अस्ति। कस्मात् वारयितुम् इच्छति गाम् इत्युक्ते यवेभ्यः माशेभ्यः वारयितुम् इच्छति। तस्मात् यवेभ्यः इति पंचमी, यवेभ्यः गां वारयति। इदानीं यवेभ्यः गां क्षेत्रे वारयति इत्यत्र क्षेत्रे इत्यस्यापि अपादानसंज्ञा स्यात्, तेन पंचमी भवतु इति प्रष्टुं शक्यते। परन्तु अत्र ईप्सितः तावत् यवः एव। ईप्सितस्य अधिकरणं क्षेत्रं वर्तते। तस्मात् ईप्सितस्य अधिकरणत्वात् अधिकरणविवक्षायां सप्तमी एव। ईप्सितस्तु यवः एव, अतः यवात् पंचमी भवति। अन्यथा क्षेत्रशब्दस्यापि अपादानसंज्ञा भवितुम् अर्हति स्म, परन्तु ईप्सितशब्दप्रयोगेन क्षेत्रं तु ईप्सितं नास्ति, ईप्सितस्य अधिकरणमेव क्षेत्रं वर्तते इति कारणात् क्षेत्रम् इत्यस्मात् शब्दात् अधिकरणसंज्ञा एव, अधिकरणसंज्ञायां सिद्धायाम् अत्र सप्तमी एव भवति इति। एवञ्च उदाहरणं यवेभ्यः गां वारयति इति। अन्तर्धौ येनादर्शनमिच्छति इति एकं सूत्रम्। अन्तर्धौ व्यवधाने सति यत्कर्मकस्य आत्मनः दर्शनस्य अभावम् अदर्शनम् इच्छति तत् अपादानसंज्ञं स्यात् इति सूत्रार्थः। मातुः निलीयते कृष्णः इति उदाहरणम्। कृष्णः दर्शनस्य अभावं कस्याः इच्छति? मातुः इच्छति। तस्मात् मातरि अपादानसंज्ञा, पंचमी विभक्तिश्च मातुः निलीयते कृष्णः इति।
तस्याः एव व्यवधानं वाञ्छति, मातुः एव व्यवधानं वाञ्छति। तस्मात् मातुः एव पंचमी विभक्तिः, मातुः निलीयते कृष्णः इति। इदानीं व्यवधाने सति यत्कर्तृकस्य आत्मनः दर्शनस्य अभावम् इच्छति तदपादानं स्यात् इति सूत्रार्थः उक्तः। अंतर्धौ इति अंतर्धौ येनादर्शनमिच्छति इति सूत्रम्। सूत्रे अंतर्धौ इति शब्दः किमर्थम् उक्तः इत्युक्ते चोरान् न दिदृक्षते। इदानीं चोरान् द्रष्टुं न इच्छति एषः, चोरान् द्रष्टुं न इच्छति, परन्तु स्वयं अंतर्धानः न जायते। चोराः मया न द्रष्टव्याः इति तस्य इच्छा। चोर विषयिनी दिदृक्षा अस्मिन् नास्ति, चोरान् न दिदृक्षते। तस्मात् अत्र पंचमी नास्ति। चोरात् बिभेति इत्यत्र तु पंचमी भवति, तत्तु भीत्रार्थानां भयहेतुः इति सूत्रेण चोरात् बिभेति इत्यत्र पंचमी तु भवति, परन्तु चोरान् न दिदृक्षते इत्यत्र पंचमी न भवति। यतः अंतर्धौ इति शब्दप्रयोगात् सूत्रे व्यवधानं यस्मात् इच्छति तस्मादेव पदार्थात्। एषः व्यवधानं नेच्छति, दर्शनमेव नेच्छति, न दिदृक्षते चोरान्, तस्मात् तत्र द्वितीया एव भवति। अनन्तरं येन अदर्शनम् इच्छति, अत्र आत्मनः अदर्शनं नेच्छति, चोरस्य अदर्शनम् इच्छति एषः। चोरान् न दिदृक्षते इत्यत्र अदर्शनम् आत्मनः नेच्छति, चोरस्य अदर्शनम् इच्छति, तस्मात् अत्र द्वितीया एव भवति। यदि आत्मनः अदर्शनम् इच्छति तर्हि तु भवत्येव, चोरात् इति भवत्येव, परन्तु अत्र आत्मनः अदर्शनं न इष्टं, चोरस्य अदर्शनमेव इष्टम् इति कारणात् अत्र द्वितीया एव। अदर्शन इच्छायां सत्यां सत्यपि दर्शने यथा स्यात्। उदाहरणार्थं देवदत्तात् यज्ञदत्तः निलीयते, देवदत्तात् यज्ञदत्तः निलीयते। यथा इच्छति इति पदं सूत्रे प्रयुक्तम्, अंतर्धौ येन अदर्शनम् इच्छति इति। अदर्शनेच्छायां सत्यां सत्यपि दर्शने यथा स्यात्। देवदत्तात् यज्ञदत्तः निलीयते इत्यस्ति, चैत्रः मैत्रात् निलीयते इत्यस्ति। अदर्शन इच्छा तु वर्तते, दर्शनं तु जायते। अदर्शन इच्छा तु वर्तते, दर्शनं जायते। तर्हि तु चैत्रः मैत्रान् निलीयते इत्येव। देवदत्तात् यज्ञदत्तः निलीयते इति, देवदत्तात् यज्ञदत्तः निलीयते, चैत्रात् मैत्रः निलीयते इति। अत्र अदर्शन इच्छायां सत्यां सत्यपि दर्शनेपि यथा स्यात्। दर्शनं जायते आत्मनः, तथापि तत्र पंचमी इष्यते। तदर्थम् इच्छति, अंतर्धौ येन अदर्शनम् इच्छति इति। अदर्शनम् इच्छति, परन्तु दृष्टिपदम् आगच्छति। एषः इच्छति अदर्शनं, सः दृष्टिपदम् आगच्छति, तदन्यत्। अतः दर्शनेच्छायां सत्यां सत्यपि दर्शने पंचमी यथा स्यात् इत्येतदर्थं। मातुः निलीयते कृष्णः, परं माता तु पश्यति कृष्णं, एषः एव इच्छति मातुः मम अदर्शनं भवेत् इति। तादृश अवस्थायामपि अपादानसंज्ञा स्यात् इत्येतदर्थम् अत्र इच्छति शब्दः प्रयुक्तः। एवञ्च आत्मनः इच्छायाम् अदर्शन इच्छायां सत्याम् एव तत्र पंचमी अपादानसंज्ञायां भवति इति तात्पर्यम्। एवञ्च आख्यातोपयोगे इति
एकं सूत्रम्। आख्यादोपयोगे इति सूत्रम् एतस्य उदाहरणं किमिति प्रथमं पश्यामः। शिष्यः उपाध्यायात् अधीते, माणवकः गुरोः अधीते। अत्र आख्यादोपयोगे इति सूत्रम्। नियमपूर्वक विद्यास्वीकारे वक्ता अर्थात उपदेष्टा, वक्ता नाम विद्यास्वीकारे वक्ता नाम उपदेष्टा, यः उपदिशति सः अपादानसंज्ञकः भवति। नियमपूर्वक विद्यास्वीकारे एव, आख्यादोपयोगे नियमपूर्वक विद्यास्वीकारे इत्यर्थः। आख्यादोपयोगे इत्यस्य नियमपूर्वक विद्यास्वीकारे इत्यर्थः। नियमपूर्वक विद्यास्वीकारे सति वक्ता उपदेष्टा अपादानसंज्ञकः भवति। तस्मात् उपाध्यायात् अधीते, अधीते नाम नियमपूर्वकं विद्याग्रहणं करोति इत्यर्थः। नियमपूर्वक विद्याग्रहणे अस्मिन् उपदेष्टा वक्ता कः? उपाध्यायः, गुरुः। तस्मात् गुरोः उपाध्यायात् इति पंचमी भवति। इदानीम् उपयोगे इति पदं प्रयुक्तम् अस्ति तत्र, उपयोगे इति। तस्य पदस्य सार्थक्यं किं? नटस्य शृणोति इति। अत्र श्रवणं तु नियमपूर्वकविद्याग्रहणं नास्ति। श्रवणं तु नियमपूर्वकविद्याग्रहणं नास्ति, केवलं शृणोति नटस्य तावदेव। केवलं श्रवणे एव तात्पर्यं, नियमपूर्वकविद्याग्रहणे तात्पर्यं नास्ति। तस्मात् नटस्य शृणोति इति षष्ठी एव भवति तत्र। अत्र यद्यपि षष्ठी अपि कारकं, सम्बन्धषष्ठी एव कारकत्वं न भजते। सम्बन्धषष्ठी एव कारकत्वं न भजते। अतः षष्ठी न कारकम् इति तु प्रायोवादमेव। षष्ठी न कारकम् इत्युक्ते सम्बन्धषष्ठी कारकं न इत्येव तात्पर्यं भवति षष्ठी न कारकम् इत्यस्य। एवञ्च जनिकर्तुप्रकृतिः इति अन्यत् सूत्रम्। जायमानस्य हेतुः अपादानं स्यात् इति सूत्रार्थः। उदाहरणार्थं ब्रह्मणः प्रजाः प्रजायन्ते इति वाक्यं। ब्रह्मणः प्रजाः प्रजायन्ते, तन्तुभ्यः पटः भवति इति। तन्तुभ्यः पटः भवति। अत्र जायमानस्य हेतुः यः वर्तते सः हेतुः अपादानसंज्ञां भजते। इदानीं प्रजाः जायन्ते, जायमानस्य हेतुः कः? ब्रह्मा वर्तते। स च ब्रह्मा अपादानसंज्ञकः भवति। तस्मात् पंचमी विभक्तिः भवति। ब्रह्मणः इति पंचमी, ब्रह्मणः प्रजाः जायन्ते इति। तन्तुभ्यः पटः भवति। पटः जायते। जायमानस्य पटस्य हेतुः कः? तन्तवः। जायमानस्य पटस्य हेतुः भवति तन्तवः। तस्मात् तन्तोः अपादानसंज्ञा भवति। अपादानसंज्ञायां सत्यां पंचमी विभक्तिः। तेन तन्तुभ्यः पटः जायते, तन्तुभ्यः पटः भवति इति। एवञ्च जनिकर्तुप्रकृतिः इति सूत्रेण जायमानस्य यः हेतुः तस्मात् हेतोः अपादानसंज्ञा विधीयते। तेन ब्रह्मणः प्रजाः प्रजायन्ते, तन्तुभ्यः पटः जायते इत्यादि प्रयोगाः सिद्धाः। अन्यच्च भुवः प्रभवः इति सूत्रमस्ति। अत्र भवनं नाम भूः, भूकर्तुः प्रभवः तथा।
हिमवतः गंगा प्रवहति इति उदाहरणम्। भुवः प्रभवः, हिमवतः गंगा प्रभवति अर्थात प्रवहति इत्यर्थः। गंगायाः प्रवाहस्य प्रभवः उत्पत्तिस्थानं किम् इत्युक्ते हिमवान्। स च हिमवान् अपादानसंज्ञां भजते, तेन हिमवतः इति। हिमवतः गंगा प्रवहति अर्थात् ततः तत्र प्रकाशते इत्यर्थः, तत्र प्रकाशते इत्यर्थः। एवञ्च प्रासादात् प्रेक्षते, आसनात् प्रेक्षते इत्यादि प्रयोगाः कथं साधवः? एतेषां प्रयोगाणां साधुत्वे न किञ्चित् सूत्रम् उपलभ्यते। प्रासादात् प्रेक्षते, आसनात् प्रेक्षते इति। तत्र ल्यप् लोभे कर्मण्यधिकरणे च, ल्यप् लोभे कर्मण्यधिकरणे च इति वार्तिकेन इमे प्रयोगाः साधवः। अर्थात् प्रासादात् प्रेक्षते इत्यस्य प्रासादम् आरुह्य प्रेक्षते, आसने उपविश्य प्रेक्षते इत्यर्थः। आसने उपविश्य प्रेक्षते इत्यर्थः। तथा च प्रासादात् प्रेक्षते, आसनात् प्रेक्षते इत्यादि प्रयोगानां साधुत्वं सिद्धम्। सुसुरात् जिह्रेति, सुसुरं वीक्ष्य लज्जाम् अनुभवति इत्यर्थः। सुसुरात् जिह्रेति इत्यस्य सुसुरं वीक्ष्य जिह्रेति इत्यर्थः। एवम् एतेषां प्रयोगानां साधुता अनेन वार्तिकेन सिद्ध्यति। तथा च गम्यमानापि क्रिया कारकविभक्तीनां निमित्तम् इत्येकं वार्तिकम्। गम्यमानापि क्रिया कारकविभक्तीनां निमित्तम् इति एकं सम्भाषणं पश्यामः। कस्मात् त्वम् इति प्रश्नः, उत्तरं ददाति नद्याः इति। प्रश्नः किमासीत्? कस्मात् त्वम् इति। उत्तरं वर्तते नद्याः इति। इदानीं गम्यमानापि क्रिया कारकविभक्तीनां निमित्तं, या क्रिया गम्यमाना वर्तते सापि क्रिया कारकविभक्तीनां निमित्तं भवति। अर्थात् कस्मात् त्वम् इति प्रश्नस्य तात्पर्यं कस्मात् त्वम् आगतोसि इति। कस्मात् त्वम् इति प्रश्नस्य तात्पर्यं किं? कस्मात् त्वम् आगतोसि, आगतः असि इति तात्पर्यं। नद्याः इति उत्तरं ददाति। नद्याः इति उत्तरं ददाति। तर्हि अत्र आगतोसि इति गम्यमानक्रियापेक्षम् अपादानत्वं कस्मात् प्रदेशात् त्वम् आगतः असि इति क्रियापेक्षमेव अपादानत्वम्। अतः अत्र गम्यमानापि क्रिया कारकविभक्तीनां निमित्तम् इति वार्तिकेन आगतोसि इति गम्यमानापि क्रिया कारकविभक्तेः निमित्तरूपेण वर्तते। तस्मात् कस्मात् इति प्रश्नः। नद्याः इत्युत्तरञ्च। यतश्च अध्वकालनिर्माणं ततः पञ्चमी इत्येकं वार्तिकम्। यतश्चाध्वकालनिर्माणं ततः पञ्चमी इति। तद्युक्तातध्वनः प्रथमा सप्तम्यौ, कालात् सप्तमी च वक्तव्या। वार्तिकत्रयम् एवं वर्तते। यतश्च अध्वकालनिर्माणं ततः पञ्चमी, तद्युक्तात् अध्वनः प्रथमा सप्तम्यौ, कालात् सप्तमी
च वक्तव्या इति वार्तिकत्रयम्। एतेभ्यः वार्तिकेभ्यः ग्रामात् वनात् ग्रामः योजनं योजने वा, वनात् ग्रामः योजनं योजने वा, वनात् योजने ग्रामः, वनात् योजनं ग्रामः इति, वनात् योजनं ग्रामः, वनात् योजने दूरे ग्रामः वर्तते इति। एवम् अन्यच्च अत्र कार्तिक्याः प्रभृति इति भाष्ये कार्तिक्याः प्रभृति इति प्रयोगः कृतः। तस्मात् प्रभृत्यर्थयोगेपि पञ्चमी भवति इति भाष्यमेव प्रमाणम्। प्रभृत्यर्थयोगे इति कथनात् आरभ्य इत्यस्य योगेपि पञ्चमी भवति। तेन मासात् आरभ्य बाल्यात् प्रभृति, बाल्यात् प्रभृति अहं पठामि, बाल्यात् प्रभृति वेदाध्ययनं करोमि, मासात् आरभ्य वर्षति देवः, मासात् आरभ्य वर्षति देवः इति। कार्तिक्याः प्रभृति इति भाष्यप्रयोगात् प्रभृतियोगे प्रभृत्यर्थयोगे च पञ्चमी भवति इति व्याख्यानेषु दृश्यते। तस्मात् बाल्यात् प्रभृति, मासात् आरभ्य इत्यादि प्रयोगाः साधुतां भजन्ते। एवञ्च आरभ्य इत्यस्य योगे द्वितीयापि भवितुमर्हति। प्रभृत्यर्थयोगे इति कथनात् आरभ्य इत्यस्य योगे पञ्चमी तु सिद्धा भाष्यप्रयोगात्। पुनः आरभ्य इत्यस्य योगे द्वितीयापि भवितुमर्हति। कथम् इत्युक्ते अवीचीमारभ्य इति क्वचित् भाष्ये प्रयोगः दृश्यते। तेन प्रयोगेन आरभ्ययोगे